इदम् आकाशवाण्याः देहली केन्द्रमस्ति। संस्कृतसौरभकार्यक्रमम् आदाय उपस्थितोऽस्मि, यस्य विषयो विद्यते धर्मशास्त्रं लोकजीवनञ्च। अहमस्मि डॉक्टर अजयकुमारः। नमो नमः श्रोतारः। अद्य अस्मिन् कार्यक्रमे मया सह वार्ताकाररूपेण वर्तते सुविख्याता संस्कृतविदुषी डॉक्टर कविता। सुस्वागतं महोदये। धन्यवादः महोदय। महोदये, अस्माकम् अद्यतनीयकार्यक्रमानुगुणं धर्मशास्त्रं नाम किम्? आम्, अवश्यमेव। वस्तुतः धर्मशास्त्रं नाम आचारशास्त्रं। केनचिदपि महात्मना, ऋषिणा, आचार्येण वा कस्मैचित् जनसमूहाय विहिता आचारव्यवहारयोः समुचिता व्यवस्था एव धर्मशास्त्रं कथ्यते। येषु ग्रन्थेषु समाजाय निर्मिताः नीतिविषयकाः सदाचारसम्बद्धाश्च नियमाः सङ्कलिताः भवन्ति, ते धर्मशास्त्रीयग्रन्थाः उच्यन्ते। यथा स्मृतिग्रन्थाः हिन्दूनां धर्मशास्त्ररूपेण प्रसिद्धाः सन्ति। एतेषु ग्रन्थेष्वपि मनुस्मृतिः प्रामुख्यं भजते। सम्यग् उक्तं भवत्या। बहुधा स्मृतयः धर्मशास्त्रञ्च पर्यायत्वेन प्रयुज्यन्ते। मनुस्मृतेः अतिरिक्तं प्रायः 20 संख्यकाः स्मृतयः प्राप्यन्ते। मनुना सहैव यमः, वसिष्ठः, अत्रिः, दक्षः, विष्णुः, अंगिरा, उशना, बृहस्पतिः, व्यासः, आपस्तम्भः, गौतमः, कात्यायनः, नारदः, याज्ञवल्क्यः, पराशरः, संवर्तः, शङ्खः, हारितश्च स्मृतिकाराः अभवन्। वस्तुतः आधुनिकसमये यन्महत्त्वं यत् स्थानञ्च संविधानस्य विद्यते, पुरा सैव स्थितिः धर्मशास्त्रस्य आसीत्। महोदये, धर्मशास्त्रविषये तु अस्माकं श्रोतॄणां स्पष्टता जाता। साम्प्रतं ते ज्ञातुम् उत्सुकाः भवेयुः यत् लोकजीवनेन किं तात्पर्यम्। अत्र लोकजीवनं नाम लोकस्य जीवनं, लौकिकं सामाजिकं वा जीवनं। लोकजीवने जनानां जीवनेन सम्बद्धाः सर्वेऽपि विषयाः समायान्ति। यथा लोकानां जनानां वा जीवनशैली, आचारः, व्यवहारः, नित्यानि नैमित्तिकानि च कर्माणि, दैनिकजीवनस्य स्थितयः, परम्पराः, उत्सवाः, व्रतादीनि च। महोदये, एवं प्रकारेण कथयितुं शक्यते यत् लोकानां जीवनेन सह सम्बद्धः प्रत्येकमपि विषयः एतदन्तर्गतं भवति। वस्तुतः धर्मशास्त्रं लोकजीवनञ्च परस्परं सहसम्बद्धौ अन्तर्गुम्फितौ च विषयौ। यतोहि धर्मशास्त्रीयग्रन्थेषु मूलतः लोकजीवनं, लोकव्यवहारः, लोकव्यवस्था, लोकनियमाश्च वर्णिताः सन्ति। अधुना वयं धर्मशास्त्रे वर्णितेभ्यः लोकजीवनस्य विविधेभ्यः विषयेभ्यः कतिचन प्रमुखाणां विषयाणां चर्चां कुर्मः। यथा वर्णव्यवस्था, राजव्यवस्था, दण्डव्यवस्था, आश्रमव्यवस्था, षोडश संस्काराः, विवाहप्रकाराः, पुत्र, दान, श्राद्ध प्रकरणानि च। कविता महोदये, धर्मशास्त्रेषु वर्णिता वर्णव्यवस्था कीदृशी आसीत्? महोदय, वस्तुतः वर्णव्यवस्थायाः आरम्भः ऋग्वैदिककाले एव जातः आसीत्। गुण कर्म विभागतः समाजस्य सर्वेऽपि जनाः 4 वर्णेषु विभज्यन्ते स्म। ब्राह्मणः, क्षत्रियः, वैश्यः, शूद्रः च। ज्ञानस्य श्रेष्ठतायाः कारणात् ब्राह्मणवर्णः सर्वश्रेष्ठः आसीत्। अध्ययनम्, अध्यापनं, यजनं, याजनं च ब्राह्मणस्य प्रमुखं कर्म भवति स्म। समाजस्य रक्षणे तत्परः वर्णः क्षत्रियः कथ्यते स्म। सर्वभूत परित्राणमेव क्षात्रधर्मः आसीत्। समाजस्य आर्थिकपक्षस्य विकासस्य भारः वैश्यवर्णे आसीत्। कथितञ्च धर्मशास्त्रे कृषि गौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजम्, यस्मै च त्रयाणां वर्णानां साहाय्यस्य सेवायाश्च कर्म दत्तमासीत्।
एतेषां चतुर्णां वर्णानां जीवनेन व्यवहारेण कार्यैः च सम्बद्धा विस्तृता नियमावली स्मृतिग्रन्थेषु प्राप्यते। सत्यं कथितं भवत्या। वस्तुतः वर्णव्यवस्थायाः यद्रूपम् अधुना दृश्यते तथा प्राचीनकाले नासीत्। अधिसंख्यकानां विदुषां मतमस्ति यत् तदानीं वर्णव्यवस्था कर्माधारिता आसीत्, न तु जात्याधारिता। एते चत्वारः वर्णाः अपि वंशगताः नासन्, परञ्च काले अतीते सति अधुना एषा वर्णव्यवस्था जातिव्यवस्था वा जन्माधारिता वंशगता च जाता। महोदये, धर्मशास्त्रेषु राजव्यवस्थायाः दण्डविधानस्य च विषये किं कथितम्? धर्मशास्त्रे क्षत्रियवर्णः एव रजोगुणस्य प्राधान्यत्वात् रक्षणकार्यस्य दायित्वकारणात् च राजपदाय योग्यः कथितः। मनुस्मृतौ राज्ञः कर्तव्यस्य विषये लिखितमस्ति। ब्राह्मं प्राप्तेन संस्कारक्षत्रियेण यथाविधि सर्वस्यास्य यथा न्यायं कर्तव्यं परिरक्षणं। तत्रोक्तं यत् राजा अग्निः सूर्यः वरुण इव च प्रतापवान् भवति। भूमिपः बालोऽपि सन् न कदाचित् अवमन्तव्यः। राज्ञा सर्वदा न्यायपूर्वकं व्यवहारः करणीयः। सत्यवादी, तत्त्वज्ञः, धर्मकामार्थकोविदः च राजा दण्डधारणयोग्यः भवति। यः राजा यथार्थरीत्या विचारं कृत्वा दण्डस्य विधानं करोति तस्य धर्मार्थकामाः वर्धन्ते। परञ्च भोगाभिलाषी क्रोधी च राजा दण्डेनैव निहन्यते। तत्रोक्तं च शास्त्रज्ञानहीनः मूढः लोभी विषयी च राजा दण्डस्य विधानं कर्तुं न शक्नोति। राजदण्डस्य महत्त्वं प्रभावः च मनुस्मृतौ वर्णितं यत् दण्डः शास्ति प्रजाः सर्वा दण्डः एवाभिरक्षति। दण्डः सुप्तेषु जागरति, दण्डः सुप्तेषु जागरति, दण्डं धर्मं विदुर्बुधः, दण्डं धर्मं विदुर्बुधः। बहु सुन्दरम्। महोदये, एवं प्रकारेण तु क्षत्रियवर्णः एव राजव्यवस्थायाः दण्डविधानस्य च अधिकारी भवति स्म। अन्याः स्मृतयः अपि प्रायः अस्मिन् विषये मनुस्मृतिम् एव अनुसरन्ति। आश्रमव्यवस्था तदानीन्तन लोकजीवनस्य एकः महत्त्वपूर्णः स्तम्भः आसीत्। राजानोऽपि इमां व्यवस्थाम् अनुपालयन्ति स्म। सत्यं कथितं भवता। आश्रमव्यवस्था धर्मशास्त्रीय लोकजीवनस्य मुख्यमङ्गमासीत्। सम्पूर्णं जीवनं चतुर्षु आश्रमेषु विभक्तमासीत्। ते च ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्न्यासाश्रमश्च। प्रथमः आश्रमः विद्यार्जनाय, द्वितीयः च विवाहादिकं कृत्वा कर्तव्यपालनाय आसीत्। तृतीये आश्रमे विविधकर्तव्यानां सम्पूर्तेः अनन्तरम् आत्मिकोन्नतये जनः वने प्रस्थानं करोति स्म। वस्तुतः वानप्रस्थाश्रमः ब्रह्मप्राप्तेः मार्गः विद्यते। एतदनन्तरं सन्न्यासाश्रमः प्रारभते स्म। सन्न्यासस्य तात्पर्यमस्ति पूर्णत्यागः। शास्त्रकाराणां मतमस्ति यत् सन्न्यासी लोकैषणां, पुत्रैषणां, वित्तैषणां च त्यक्त्वा ग्रामात् बहिः गृहहीनरूपेण निवसेतिति। महोदये, आश्रमव्यवस्था इव धर्मशास्त्रे एका अन्या व्यवस्था विद्यते या सम्पूर्णं मानवजीवनम् एकसूत्रे बध्नाति। तदस्ति षोडशसंस्काराणां व्यवस्था। गर्भाधानाद् आरभ्य मृत्युपर्यन्तं मनुष्यस्य जीवनं षोडशसंस्कारेषु निबद्धम् आसीत्। एतेषु त्रयः संस्काराः गर्भाधानं, पुंसवनं, सीमन्तोन्नयनं च मनुष्यस्य जन्मनः पूर्वमेव भवन्ति स्म। सम्यक् वदति भवान्। मनुष्यस्य जन्मसमये नाभिच्छेदनात् पूर्वमेव जातकर्म संस्कारः भवति स्म। जन्मनः 10मे दिवसे
नामकरणं, तदनु कर्णवेधनं, तृतीये मासे निष्क्रमणं, षष्ठे मासे अन्नप्राशनं, जन्मनः तृतीये वर्षे च चूडाकरणसंस्कारः क्रियते स्म। संस्कारेषु सर्वाधिकं महत्त्वपूर्णमासीत् उपनयनसंस्कारः, येन जनः द्विजत्वं प्राप्नोति स्म। तदनन्तरं केशान्तः, वेदाध्ययनस्य समाप्तौ च समावर्तनसंस्कारः भवति स्म। तदनु धर्मार्थकामानां संसिद्धये विवाहसंस्कारः जायते। अन्तिमसंस्कारः अन्त्येष्टिसंस्कारः आसीत्, येन मानवस्य इहलौकिक अस्तित्वस्य पटाक्षेपः भवति स्म। एते सर्वे संस्काराः स्मृतिग्रन्थेषु विशदतया वर्णिताः सन्ति। महोदये, भवती सम्यक् कथयति, परम् अधुना तु मुख्यतः नामकरणं, मुण्डनं, विवाहः, अन्त्येष्टिप्रभृतयः केचन संस्काराः एव अवशिष्टाः सन्ति। एतेष्वपि विवाहसंस्कारः धार्मिकसंस्कारत्वेन परिगणितः। विवाहश्च अष्टविधः प्रोक्तः धर्मशास्त्रेषु। स च ब्राह्मविवाहः, दैवविवाहः, प्राजापत्यविवाहः, आर्षविवाहः, राक्षसविवाहः, आसुरविवाहः, गान्धर्वविवाहः, पैशाचविवाहश्च। एतेष्वपि आद्याः चत्वारः विवाहाः एव धर्म्याः प्रशस्ताश्च मताः। धर्मशास्त्रेषु सर्वेषां वर्णानां कृते एव सगोत्रविवाहस्य निषेधः कृतः। यथोक्तम् आपस्तम्बधर्मसूत्रे सगोत्राय दुहितरं न प्रयच्छेदिति। तदानीन्तन समाजे अनुलोमविवाहः, प्रतिलोमविवाहश्च निषिद्धौ आस्ताम्। यतोहि एताभ्यां विवाहाभ्याम् उत्पन्ना सन्ततिः वर्णसङ्करः, अन्त्यजः, चाण्डालश्च कथ्यते स्म इति। आम् महोदय, विवाहस्य विभिन्नेषु उद्देश्येषु मुख्यम् आसीत् पुत्रप्राप्तिः। अस्माकं धर्मशास्त्रेषु पुत्रस्य अत्यधिकं महत्त्वं दृश्यते। संस्कारेषु पुंस्वनसंस्कारेणापि एतत् स्पष्टीभवति। मनुस्मृतौ 12 विधाः पुत्राः वर्णिताः, यथा औरसः, क्षेत्रजः, दत्तकः, गूढोत्पन्नः, कानीनः, सहोडः इत्यादयः। समीचीनम् उक्तं भवत्या। अयि श्रोतारः, किं बहुना जीवनस्य कोऽपि पक्षः न वर्तते एतादृशः यस्य नियमनं वर्णनं च धर्मशास्त्रेषु न प्राप्यते। वस्तुतः धर्मशास्त्राणाम् उद्देश्यमेव लोकजीवनेन सम्बद्धानां विविधविषयाणां स्पष्टीकरणं, नियमनं च आसीत्। एतानि धर्मशास्त्राणि अनेकेषु क्षेत्रेषु अधुनापि लोकजीवनं प्रेरयन्ति, प्रेरयिष्यन्ति च। विषयस्तु अनन्तपारः। इदानीं भवद्भिः श्रुतः संस्कृतसौरभकार्यक्रमः, यस्य विषयः आसीत् धर्मशास्त्रं, लोकजीवनं च। वार्ताकारौ आस्तां डॉक्टर अजयकुमारः, डॉक्टर कविता च। साम्प्रतं कार्यक्रमोऽयं सम्पन्नतां याति। नमो नमः।